ऊँ क्लीं ग्लौ गंग गणपत नमदर्वजन मे वजमा स्वाहा ओं श्रीं श्री आये नम शिवशक्तून ओं नम शिवाय ओम श्री गुणव्यो नम मुगलजल्लवेणु गोपालेय स्वामीन ओं श्रां ओम जां मई ओम र्रां धूम तम गन्म नम शिवाय వేణుదత్త్రే నమో ఐంద్రౌపురం శ్రీ వేణుదత్తలక్ష్మీదేవ్యై నమోం హ్రీం రాం హ్రీం రాం విష్ణుశక్దేన చక్రమా నమో ఓం పూర్ణస్వర్ణకుభకలిచమా నమ శ్రీమాత్రే నమ శ్రీ బాలా త్రిపుర సుందరీ బాళాత్రిపురసందరీదేవ్యై నమ బాదేవ్యమవాత్రి స్తోత్రం विद्याक्षमाला क्षमाला सुगपालमोद्र राजत्करां कुन्दसमानकिं मुक्तापलालङ्कृतशोभनाङ्गीं बालाम् भजे वामय सिद्धिहेतोः भजे कल्पवृक्षाद निशन्नाम् मधावोर्निताक्षीं करैबीजपूरं कपालेषु चापं सपाशां कुशं रक्तवन्नां दधानां व्याख्यानमुद्रामृतकुम्भविद्याम् अत्र स्रजं सन्ददतिं कराब्धेः चिद्रूपिणीं शारद

आरक्ताम आर से चिकन्दा मंगेता जाता दूतानु बद्धस्राजम बंधों रक्तां गोजाध्यासिनीम त्वां ध्यायां मिच्छत्र भोजां त्रिनयनामा भीनवरम्यस्तनीम मध्येनिम नवलित्रयं पद्रोपसंपत्तये आधारे तरुणाकबिंबरुचि सोम प्रभं वागव बीज मन्मधमींद्र गोपक निभमसंथित रे ब्रह्म पदे चम पंद्र प्रभासुरम ये ध्यां पदत्रये ते पदम रक्ताम्बरां चन्द्रकलावतं सां समुद्यतादित्यनिभां साम। त्रिनेत्रां विद्याक्षमालाभयदानहस्तां ध्यायामि बालामरुणाम्बुजस्ताम् अकलङ्कशङ्काभात्यत्र चन्द्रकलावती मुद्रा पुस्त पातु वां परमाकलाम् मातुलेंगा पायो जन महस्तांकन पद्मासनगतां बालां ज्ञायामिधान धनसिद्धये वरपीयोषकालशा सुधां सुदाम श्रवणं ज्ञानाप्ते ब्रह्मरंद्रेविचिंताये सुक्लां बरां सेशां जायाम हम जायाम या जायाम आरो जायाम यारो जदायिनी रुणिपाश धारा देवी रत्नालंकार भूषिता अकारादिचकारावयवशालिनी प्रसन्ना मरुणा के सोमन पुस्तक जप वरदा भय चिन्ह बाहुल के कर्पूरा मल देह वाईश्वरी तो दया सुमम इति श्री बाला वांछा दात्री सोत्रम संपूर्णम ओम बाला नमः ओम बाला नमः श्रीबाला मकरन्दस्तव श्रीरुद्ररुवाच श्रुमि प्रवक्ष्यामि मकरन्दस्तवं शुभं गोप्य गोप्यतरं गोप्यं महाकौतूहलम्बरम् बालाया परमेशाण्याः पोत्रकूडा मणिश्चिदे मकरंदस्य स्तोत्रस्य ऋषिन्नारद संज्ञकः श्री बाला देवतात्मता ऐं बीजं शक्तिः सौप्रक्तं केलकं प्रौक्तं भोगमूर्तस्य नियोगप्रकीर्तितः नमस्तेस्तु परां सिक्तिं नमस्ते, नमस्ते भक्तवत्सले नमस्तेस्तु गुणातीतां बालां सिद्धिप्रदाम्बिकां भवदुःताब्धिति दुःखाब्धितरतरणीं परं निर्वाणदायिनीं दनदां ज्ञानदां सत्यां श्रीबालां प्रणमां सिद्धिप्रदां ज्ञानरूपां चतुर्वर्गफलप्रदाम् आदिव्यादिहरं वन्दे श्रीबालां परमेश्वरीम् अहङ्काररूपिणीं भद्रां क्लीङ्कारगुणसम्भवां सौः श्रीं बालां बालार्कसङ्गम् ऊर्वां नायेश्वरीं देवीं रक्तां रक्तविलेपनाम् रक्तवस्त्रधरा सौम्यां श्रीबालां प्रणवां न्यघं राजराजेश्वरीं देवीं रजो गुणात्मिकां भजे ब्रह्मविद्यां महामायां त्रिगुणात्मक रूपिणीं च पंचमका पंचमकार पंचमकार वट्टकां पंचभूतात्मिकां जैव नमस्ते करुणामयीं सर्वदुःखहरं दिव्यां सर्वसौख्यप्रदायिनी सिद्धिदां मोक्षदां बद्राम श्रीबालां भावयम यहं नमस्तस्य महादेवे देवदेवेश्वरी पदे तनोपद्रवनासिण्यै बालायै शततम नमः गुह्या गुह्यतरं गुप्तम गुखीयसि देवपूजितं हरमौलीस्थिता देवीं बालांवासीद शिवा व्रण व्रणहा सोमतिलका सोम पानरता सोम सूर्याग्निने वंदेहर वचिंत्या हर हर वल्लभा चिञ्चाकाररूपाभ्या हरवल्लभाम् अचिञ्चाकाररूपाभ्यां ओकाराक्षररूपिणीम् त्रिकालसंज्ञारूपाभ्यां भजामि भद्रिणीं कीर्तिदां योगदं राधा सौख्यनिर्वाणदं तथा मन्त्रसिद्धिप्रदामि सृष्टिस्थित्यन्धकारिणीम् नमस्त जगद्दात्री जगत्चंबिकेवृद्धि देवी श्री विद्याय नमोस्ते दयाूप्य नमस्तेपारूप्य नमोस्त शांतिरूप्य नमस्ते धर्म्य नमो नमः पूर्ण ब्रह्मस्वूपेण्य नमस्ते सो नमो नमः वाय सर्वाय नमस्ते नमो नमः उत्मा परात्मा जे महात्मा नमो नमः आधारकुंडली भूयो भूय नवा षट्चक्रभेदिनी पूर्ण षणा पूर्णा शरी परा परा परात्म सिद्धा श्रीबाला शरण मम श्रीमकरन्दाख्यं स्तोत्रं सर्वागमोक्तकं स्तोत्तरराजमिदं देवी धारय त्वं कुलीश्वरी पुण्यं यशस्यमायुष्यं देवानामपि दुर्लभम् पाठमात्रेण देवेति सर्वारिष्टं न विरस्यति इति श्रीरुद्रवामयामले श्रीबालामकरन्दस्तवः सम्पूर्णम् ओम श्री बालाजेय नमः ओम श्री बालाजेय नमः ओम श्री बालादीय नमः श्री बाला महामाला अध्यक्षे नमः श्री बाला महामाला अध्यक्षे ओम नमो भगवती पराशक्ति चिंडिक पालिनी योगिनी अट्टाट्टहासिनी ओढ़ाओ ध्यान पीठ निवासिनी ये ये ही बीटे महाबीटे श्रीम श्रीम आइम सो सर्व कार्यार्थ योगिनी योग पीठ स्थिते चरित्रिपदे निवासिनी वेतालापस्कारम

अन्तस्थितं मां गृहपरिवारान् रक्ष रक्ष सर्वशङ्का विनाशय विनाशय एकाक्षरि चक्षरि चक्षरि पञ्चाक्षरि कालमृत्युं निवारय निवारय बन्धय बन्धय श्रावय श्रावय ग्रासय ग्रासय ओढ्याण पीठप्रसादिनि जालन्धरपीठप्रसादिनि कामगिरिपीठप्रसादिनि देवि तत्प्रसादं कुरु कुरु एकाहिक व्याहिक त्र्याहिक चातुर्दिकादि सर्वज्वरान् नाशय नाशय सर्वं भर्तृय भर्तृय वष्टय वष्टयज्व नाशय नाशय है ये हे हि इन्द्रवज्रेण यमदण्डेन गरुडपक्षवाचेन महाकाली स्वरूपिणि सर्वानद्धानपो सर्वानद्दानावापो विद्रावय विद्रावय निर्भयं कुरु कुरु मां रक्ष रक्ष मम मम भयं ममा भयं कुरु कुरु मम भयं कुरु कुरो सर्वविद्यावाग्धोरणीं कुरु कुरु ऐं क्लीं सौः सौः क्लीं ऐ मम सर्वजनवशं कुरु कुरु मम दुरितां हुं ह स्वाहा इति श्रीबालामहामाराजम्बूर्णम् ॐ ीबालादेव्यै नमः ॐ श्रीबालादेव्यै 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 नमः बालामन्त्राक्षस्तोत्रम् अइंकारी के का समस्त शत्रु रचना आवेद्य आवेज्य मूर्तिम प्रदाम इसेरिया जी का मस्त भोग बलदाम इसेरिया दाम पुष्पिदीम अइंद्रविया करनादी शास्त्रवरदाम इरावता राजिताम इशानी भुवनत्रयश्च जननीम लिंग करैका समस्त वश्य करिणीं क्लीम पंचबाणात्मिकाम् क्लीम विद्रावणतानिनें वरशिवाम क्लिन्दां शिवालिङ्गिताम् क्लीभोपे क्ली प्रणम प्रडमं भवानी भवती यात्वा हृदंबोरुहे क्लिन्ना शेषवसी करो भवति यत्कि यत्कि नौम्यहं

इति श्रीबालास्तोत्रं सम्पुबालामन्त्राक्षरस्तोत्रं सम्पूर्णम् ॐ श्रीबालादेव्यै नमः ॐ श्रीबालादेव्यै नमः ॐ श्रीबालादेव्यै नमः ॐ श्रीबालादेव्यै नमः ॐ श्रीबालादेव्यै नमः

ओम श्री बालादेव नम ओम श्री बालादेव नम ओम श्री बालादेव नम श्री बाला देव जय नम श्री बाला देव सुंदरी नम ओम श्री बाला देव सुंदरी नम ओम श्री बाला देव सुंदरी नम श्रीबलमुक्तबलिस्तोत्रम् बालार्गकोटिरुचिरां कोटिब्रह्माण्डभूषितां कन्दर्पकोटिलावण्यां बालां वन्दे शिवप्रियानिकोटिप्रभां सोष्मां कोटिकोटिसहेलिनीं वरदां रक्तवर्णं च बालां वन्दे सनातनीं ज्ञानरत्नाकरां भीमां परब्रह्मावतारिणे पंच प्रेतासन बालां वंदे गुहाशया परा प्रजादा प्रसा प्रसाद मूर्धिस्तां प्रपवित्रं पात्रधारिणी पशुपाशस्थिदां तीक्ष्णां बालां वंदे शिवासनां गिरिजां गिरिमध्यस्थां देहरूपां ज्ञानदायिनीं गुह्यतत्त्वपरां चाद्यां बालां वन्दे पुरातनीं पुराकोटिसुसौन्दर्यां चन्द्रकोटिसुशीतलाम् आशावासां परां देवीं वन्दे बालां कपर्दिनीं रोष्टेष्टिच्छन्तकारिणीं त्रिगुणात्मकरूपिणीं कालग्रसनसामर्थ्यां बालां वन्दे फलप्रदाम् यज्ञनाशीं यज्ञदेहां यज्ञकर्मसुभप्रदां जीवात्मविश्वजननीं बालां वन्दे परात्परम् इत्येतत् परमं गुह्यं नाम्ना मुक्तावलेस्तवं ये पठन्ति महेशानि फलं वक्तुं न शक्यते गुह्याद्गुह्यतरं गुह्यं महागुह्यं वरानने विद्यादि लवते विद्यां धनार्जे लभते धनम् कन्यादि लभते कन्यां मोक्षार्थे मोक्षमापूय बहुनात्र किमुक्तेन चिन्तामणिरिवापरम् गोपनीयं प्रयत्नेन गोपनीयं नशं न संसयःभ्यो नैव दातव्यम् किमन्यो श्रोतुमिच्छसि విష్ణుమయామే శ్రీ బాళ స్తోత్రం సంపూర్ణం లోకా సమస్త ఓం శాంతి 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 హే స్వస్తి ఈ బాల త్రిపుర సుందరి మంత్రాలను ఉదయం మధ్యాహ్నం సాయంత్రం వింటూ ఉన్నట్టయితే ఆయురారోగ్య ఐశ్వర్యాభివృద్ధి కలుగుతుంది సర్వకార్య జయం కలుగుతుంది విద్య ఉద్యోగ వివాహ సర్వకార్య సిద్ధి కలుగుతుంది శుభకార్యాలు కలుగుతాయి సదన సదనం ఆనందంతో వెళ్లి విరుస్తుంది శుభం భూయా భవంతు Fast.